వారి ఛానల్ ప్రేక్షక మహాశేయులకు స్వాగతం శ్రీ అయ్యప్ప అష్టోత్ర శతనామావళి ఓం మహాశాస్తాయ నమః ఓం మహాదేవాయ నమః ఓం మహాదేవస్తుతాయ నమః अव्ययाय नमः ॐ लोककर्त्रे नमः ॐ लोकभर्त्रे नमः ॐ लोकहत्रे नमः ॐ परात्पराय नमः लोकरक्षाय नमः ॐ ध्वनिने नमः ॐ तपस्विने नमः ॐ भूतसैनिकाय नमः ॐ मन्त्रवेदिने नमः य नमः ॐ जगदीश्वराय नमः ॐ लोकाध्यक्षाय नमः ॐ अग्रगण्याय नमः ॐ श्रीमते नमः पराक्रमाय नमः ॐ सिंहारूढाय नमः ॐ गजारूढाय नमः ॐ हयारूढाय नमः य नमः ॐ महेश्वराय नमः ॐ नानाशस्त्रधराय नमः ॐ अर्काय नमः द्यविशारदाय नमः ॐ नानारूपधराय नमः ॐ वीराय नमः ॐ नानाप्राणिनिषेविताय नमः शाय नमः ॐ भूतपूजिताय नमः ॐ भुजङ्गाभरणोत्तमाय नमः ॐ इक्षुधन्विने नमः ॐ पुष्पाभरणाय नमः ॐ महारूपाय नमः ॐ महाप्रभवे नमः निधये नमः ॐ महागुणाय नमः ॐ महाशैवाय नमः ॐ महारुद्राय नमः वैष्णवाय नमः ॐ विष्णुरूपकाय नमः ॐ विघ्नेशाय नमः ॐ वीरभद्रेशाय नमः भैरवाय नमः ॐ षण्मुखाय नमः ॐ ध्रुवाय नमः ॐ मेरुशृङ्गसमासिनाय नमः निसङ्घनिषेविताय नमः ॐ देवाय नमः ॐ भद्राय नमः ॐ जगन्नाथाय नमः गणनाय नमः ॐ गणनाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः मयिने नमः ॐ महाज्ञानिने नमः ॐ महास्थिराय नमः ॐ देवशास्त्रे नमः भूतशास्त्रे नमः ॐ भीमहासपराक्रमाय नमः ॐ नागहाराय नमः ॐ नागकेशाय नमः व्योमकेशाय नमः ॐ स्नानिने नमः ॐ सुगुणाय नमः ॐ निर्गुणाय नमः ॐ नित्यतृप्ताय नमः ॐ निराश्रयाय नमः ॐ लोकाश्रयाय नमः गणाधीशाय नमः ॐ चतुष्टष्टिकलोमयाय नमः ॐग्यजुस्सामाधर्वरूपिणे नमः कासुरभञ्जनाय नमः ॐ त्रिमूर्तये नमः ॐ दैत्यदमनाय नमः ॐ प्रकृतये नमः पुरुषोत्तमाय नमः ॐ कालज्ञानिने नमः ॐ महाज्ञानिने नमः ॐ कामदाय नमः कमलेक्षणाय नमः ॐ कल्पवृक्षाय नमः ॐ विद्यावृक्षाय नमः ॐ विभूतिदाय नमः संसारतापनिक्षेत्रे नमः ॐ पशुलोकभयङ्कराय नमः ॐगहन्त्रे नमः ॐ रोगहन्त्रे नमः प्राणदात्रे नमः ॐ परगर्वविभञ्जनाय नमः ॐ सर्वशास्त्रार्थत्वज्ञाय नमः नीतिमते नमः ॐ पापभञ्जनाय नमः ॐ पुष्कलापूर्णसंयुक्ताय नमः परमात्मने नमः ॐ सताङ्गतये नमः ॐ अनन्तादित्यसङ्काशाय नमः ॐ सुब्रह्मणामजाय नमः ॐ बलिने नमः ॐ भक्तानुकम्पिने नमः ॐ देवेशाय नमः ॐ भगवते नमः वत्सलाय नमः ॐ श्रीपूर्णपुष्कला समेत हरिहर पुत्र अय्यप्पस्वामिने नमः इति श्री अय्यप्प अष्टोत्तरशतनामवलि सम्पूर्णम् ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలియజేయండి అలాగే